संस्कृत समारोह अवसरे अष्टादश श्लोकी गीता आवृत्तिं कुर्मः। वसुदेवं सुतं देवं कंसचारुणमर्दनं देवकी परमानन्दं कृष्ण वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। अथ अष्टादश श्लोकी श्रीमद्भगवद्गीता। श्री अर्जुन उवाच निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। श्रीभगवान् उवाच योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते। कर्मेन्द्रियाणि संयम्य ये आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। यतेन्द्रियं मनोबुद्धि मुनिर्मोक्षपरायणः विगतेच्छा भयो क्रोधो य सदा मुक्त एव सः। युक्ताहारो विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगभवः